श्रीमद्भगवद्गीता आधार प्रथमोऽध्यायः अर्जुन विषादयोगः धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवश्चैव किमकुर्वक सञ्जय सञ्जय उवाच दुष्टवातु पाण्डवानीकं यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यतां पाण्डुपुत्राणाम् आचार्यमान्तीं च यूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमा अर्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महार्दः दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिबोधश्च साइभ्यश्च नरपुङ्गवः. Thank you for watching. Please like and subscribe.